मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि वजेन्द्रभानुनन्दिनि वजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रबालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं तृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटि शारदेन्दुमण्डले विचित्रचित्रसञ्चरचकोरशावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशेषहावभाव धीरहीरहारभूषिते प्रभूतशातकुम्भ कुम्भकुम्भिकुम्भस्तुस्तनी प्रशस्तमन्दहास्यचूर्ण पूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मृणालवालवल्लरी तरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलन्मिलन्मनोज्ञमुक्तमोहिनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। सुवर्णमल्लिकाञ्चित त्रिरेककम्बुकण्टगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीदिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमानपुष्पमेकलागुने प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिका वरोहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनेकमन्त्रनादमञ्जुनूपुरारव स्खलत् समाजराजहंसवंश निक्षणाति गौरवे विलोलहेमवल्लरी विडम्बिचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनन्तकोटिविष्णुलोकनम्नपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्चजा वरप्रदे अपारसिद्धिरुद्धिदिग्धसत्पदाङ्गुलीनके कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मकेश्वरी क्रियेश्वरी स्वदेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोऽस्तु ते। इति ममद्भुतं स्तवं निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनं। भवेत् तदैव सञ्चित त्रिरूपकर्मनाशनं लभेत् तदा वजेन्द्रसूनुमण्डलप्रवेशनं। राकायां च सिताष्टाभ्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् साधकः सुधीः। यं यं कामयते कामं तं तमाप्नोति साधकः राधाकृपाकटाक्षेन भक्तिः स्यात् प्रेमलक्षणा।
उरुन्दग्ने नाभिदग्ने ह्यदग्ने कण्ठदग्नके राधाकुण्डजले स्थिता यः पठेत् साधकः शतं तस्य सर्वार्थसिद्धिः स्यात् वाक्सामर्थ्यं तथा लभेत् ऐश्वर्यं च लभेत् साक्षादृशा पश्यति राधिकां तेन स तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेशं च ददाति श्रीव्रजातिपः अतः परतरं प्राप्यं वैष्णवस्य न विद्यते इति श्रीमद्दूद्वात्मये श्रीराधिकायाः कृपाकटाक्षस्तोत्रं सम्पूर्णम्।